आगे जय जगन्नाथ। हरि बोला, हरि हरि बोला, हरि हरि बोला। हरि बोला, हरि हरि बोला। हरि बोला, हरि हरि बोला, हरि हरि बोला। नमस्ते गणपतये तमेवं तमेवं केवलं कर्तासि तमेवं केवलं कर्तासि तमेवं सर्वं खल्विदब्रह्मासि एतं वच्मि सत्यवच्मि तवत्वमामम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवानुतनवशिष्यम् सर्वोतो मां पाहि पाहि समन्ता त्वं सर्वं जगदिदं त्वयिलयमिष्यति त्वं भूमिरापो नलोऽनिलनभः त्वं चत्वारि वाक्प्रदानि त्वं यस्सु हरि बोला, हरि हरि बोला, हरि हरि बोला। गणादि पूर्वमुच्चार्य वर्णादि अनुस्वारः परतरः परसिन्धुलसितं तारेण धृतम् एतत्तमनुच्छेदम् अकारपूर्वयुक्तम् अकारमध्यमरूपम् अनुस्वारस्याशक्ति निचतगायत्री छन्दं गणपतिर्देवताम् मङ्गलं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमुशधारिणं रथजं वरदं हस्ते विघ्नाणं रक्ताम्बोदरं शोरकं कर्णकं रक्तवाससं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सत्याय ब्रह्मोदे पुरुषः परा नमो प्रातपं शान्तिः शान्ति अन्पदयः शान्तिर्विश्वेवाः शान्ति ब्रह्म शान्ति सर्वविश्व शान्तिः शाम शान्तिरेव